ओम श्री कुबेराय यक्षराजाय नमस्तुभ्यं धनवंतरिं भगवन् षोडशाक्षरं समृद्धिं देहि च नमोऽस्तुते। ओम श्री कुबेराय यक्षराजाय नमस्तुभ्यं धनवंतरिं भगवन् षोडशाक्षरं समृद्धिं देहि च नमोऽस्तुते। ओम श्री कुबेराय यक्षराजाय नमस्तुभ्यं धनवंतरिं भगवन् षोडशाक्षरं समृद्धिं देहि च नमोऽस्तुते। ओम श्री कुबेराय यक्षराजा नमस्तुभ्यं धनवंतरिं भगवन् षोडशाक्षरं समृद्धिं देहि च नमोऽस्तुते। ओम श्री कुबेराय यक्षराजा नमस्तुभ्यं धनवंतरिं भगवन् षोडशाक्षरं समृद्धिं देहि च नमोऽस्तुते। ओम श्री कुबेराय यक्षराजा नमस्तुभ्यं धनवंतरिं भगवन् षोडशाक्षरं समृद्धिं देहि च नमोऽस्तुते। ओम श्री कुबेराय यक्षराजा नमस्तुभ्यं धनवंतरिं भगवन् षोडशाक्षरं समृद्धिं देहि च नमोऽस्तुते। ओम श्री कुबेराय यक्षराजा नमस्तुभ्यं धनवंतरिं भगवन् षोडशाक्षरं समृद्धिं देहि च नमोऽस्तुते। ओम श्री कुबेराय यक्षराजा नमस्तुभ्यं धनवंतरिं भगवन् षोडशाक्षरं समृद्धिं देहि च नमोऽस्तुते। ओम श्री कुबेराय यक्षराजा नमस्तुभ्यं धनवंतरिं भगवन् षोडशाक्षरं समृद्धिं देहि च नमोऽस्तुते। ओम श्री कुबेराय यक्षराजा नमस्तुभ्यं धनवंतरिं भगवन् षोडशाक्षरं समृद्धिं देहि च नमोऽस्तुते। ओम श्री कुबेराय यक्षराजा नमस्तुभ्यं धनवंतरिं भगवन् षोडशाक्षरं समृद्धिं देहि च नमोऽस्तुते। ओम श्री कुबेराय यक्षराजा नमस्तुभ्यं धनवंतरिं भगवन् षोडशाक्षरं समृद्धिं देहि च नमोऽस्तुते। ओम श्री कुबेराय यक्षराजा नमस्तुभ्यं धनवंतरिं भगवन् षोडशाक्षरं समृद्धिं देहि च नमोऽस्तुते। ओम श्री कुबेराय यक्षराजा नमस्तुभ्यं धनवंतरिं भगवन् षोडशाक्षरं समृद्धिं देहि च नमोऽस्तुते। ओम श्री कुबेराय यक्षराजा नमस्तुभ्यं धनवंतरिं भगवन् षोडशाक्षरं समृद्धिं देहि च नमोऽस्तुते। ओम श्री कुबेराय यक्षराजा नमस्तुभ्यं धनवंतरिं भगवन् षोडशाक्षरं समृद्धिं देहि च नमोऽस्तुते। ओम श्री कुबेराय यक्षराजा नमस्तुभ्यं धनवंतरिं भगवन् षोडशाक्षरं समृद्धिं देहि च नमोऽस्तुते। ओम श्री कुबेराय यक्षराजा नमस्तुभ्यं धनवंतरिं भगवन् षोडशाक्षरं समृद्धिं देहि च नमोऽस्तुते।